अस्मद्गुरुभ्यो नमः श्रीमते रामानुजाय नमः अथ श्री सीतारामाचार्य स्वामिनां प्रपत्ति स्तोत्रम् अस्ते को रघुनाथ पूर नगरो यत्रास्ति सरयू नदी तत्रत्यान् विमुखान् हरेर्बहुजना नोत्तारकं यत्नतः श्रीरामानुजदास संज्ञक मुखै श्रीवैष्णवै सेवितम् सीताराम पदारविन्द युगलम् नित्यं त्वहं संश्रये श्रीमद्वेङ्कटनाथ प्राणजनकम् दिव्योर्ध्वपुण्ड्रं धृतम् भक्तानां भयंकरं गुणनिधिं पीताम्बरालङ्कृतम् सेव्यं श्रीपतिभक्तवृन्दसहितं कारुण्यपूर्णं गुरुं सीतारामपदारविन्दयुगलम् नित्यं त्वहं संश्रये श्रीमद्वैष्णवसेवने सुनिरतं ज्ञानाब्धिचन्द्रं प्रभुं मात्सर्यस्य विनाशने सुनिरतं तत्त्वार्थचिन्तामणिम् शिष्याभीष्टप्रदायकं द्विजवरं वैकुण्ठदाने रतं सीतारामपदारविन्दयुगलं नित्यं त्वहं संश्रये आर्तत्राणपरायणं हरिनिभम् श्रीपूर्णमल्लगृहे पाषण्डद्रुमभेदकं रघुपतेर्नामैव संरक्षकम् इत्येवं प्रतिपादयन्तमखिलं ज्ञानार्थसंसिद्धिदम् सीतारामपदारविन्दयुगलं नित्यं त्वहं संश्रये कटनीपत्तनवासिनां सुखकरं प्राणप्रियं सुन्दरं श्रीमद्वैष्णवधर्मशिक्षणपरं श्रीवेङ्कटेशप्रियम् श्रीगोवर्धनदासमध्यहृदये नित्यं मुदाराजितम् सीतारामपदारविन्दयुगलं नित्यं त्वहं संश्रये श्रीमद्देशिकपादपद्ममधुपम् श्रीराघवेन्द्रप्रियं श्रीमद्वेङ्कटनाथलालनरतं सीताक्षमालायुतं वात्सल्यादिगुणोज्ज्वलं शुचितरं श्रीवैष्णवानन्ददम् सीतारामपदारविन्दयुगलम् नित्यं त्वहं संश्रये श्रीभाष्यकारजनकाय दयार्णवाय वैकुण्ठमण्डपजनप्रियरक्षकाय श्रीमत्प्रपन्नजनरक्षणतत्पराय कल्पद्रुमाय गुरुवे तु नमो नमस्ते श्रीभाष्यकारजनकाय दयार्णवाय वैकुण्ठमण्डपजनप्रियरक्षकाय श्रीमत्प्रपन्नजनरक्षणतत्पराय
కల్పద్రుమాయ గురువేతు నమో నమస్తే. సీతారామాభిర్గురో ప్రపత్తిం పఠతాం ఖలు మంగళాశాసనం చాపే భక్తిర్భవతి దేశికే. సీతారామాభిర్గురో ప్రపత్తిం పఠతాం ఖలు మంగళాశాసనం చాపే భక్తిర్భవతి దేశికే.